ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಗುರುವಾರದ ಈ ದಿನ ನಾವು ಶ್ರೀ ಗುರುದೇವರ ಒಂದು ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರವನ್ನು ಸಾಕ್ಷಾತ್ ಮಹಾದೇವದೇವರು ಪಾರ್ವತಿ ತಾಯಿಗೆ ಹೇಳಿರುವುದು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ಸರ್ವಗುರುಗಳ ಮಂತ್ರ ಕೇಳಿದ ಫಲ ಸಿಗುತ್ತದೆ ಈ ಮಂತ್ರವು ಎಷ್ಟು ಶಕ್ತಿಶಾಲಿ ಎಂದರೆ ಈ ಮಂತ್ರ ಪೂಜೆ ಜಪ ತಪ ಹಾಗೂ ಭಕ್ತಿ ಮಾಡಿದಕ್ಕಿಂತ ಅಧಿಕ ಫಲವನ್ನು ಕೊಡುತ್ತದೆ ಈ ಮಂತ್ರವನ್ನು ಪ್ರತಿ ಗುರುವಾರ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಉತ್ತಮ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಗ್ಯಾಸ್ಟ್ರಿಕ್ ಇಂದ ಹಲವಾರು ಮಂದಿಗೆ ಎದೆ ಉರಿಯುವಿಕೆಯ ಸಮಸ್ಯೆ ಬರುತ್ತದೆ ಈ ರೀತಿಯಾದಾಗ ಅರ್ಧ ನಿಂಬೆ ರಸಕ್ಕೆ ಅರ್ಧ ಚಮಚ ಜೇನುತುಪ್ಪವನ್ನು ಹಾಕಿ ಚೆನ್ನಾಗಿ ಮಿಕ್ಸ್ ಮಾಡಿ ಸೇವಿಸಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಎದೆ ಉರಿ ಕಡಿಮೆಯಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ತಸ್ಮೈ ಶ್ರೀ ಗುರುವೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಪ್ರತ್ಯಾಹಾರಂ ಯಜಜನಂ ಪ್ರಾಣಾಯಾಮ್ಯಾಸ ವಿಧಾನಂ इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनम् प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् <smart> इष्टे <pharmacopto> पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनम् प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् <Sweak> इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप जपतप भक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप जपतप भक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनम् प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनम् प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतप भक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्नगुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजजनं प्राणायाम्यासविधानम् इष्टे पूजा जप तप जपतपभक्तिर्न गुरोरधिकम् प्रत्याहारं चेन्द्रिययजनं प्राणायाम्यासविधानम् इष्टे पूजा जप जपतप भक्तिर्न गुरोरधिकम्